ప్రార్థన చేయండి, స్మరణ చేయండి. మీ యొక్క ఆచార్యులను, గురువులను, குலதெய்வத்தனோ பிரார்த்தனை செய்யண்டி. பக்தர்கள் எல்லாருமே தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ, ஸ்மரண பண்ணுங்கோ. உங்களுடைய ஆச்சாரியனை, குலதெய்வத்தையே பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ, ஓம் அஸ்மத் பரமகுருப்யோ நமஹ, ஓம் அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ, ஓம் அஸ்மத் சர்வகுருப்யோ நமஹ, श्री वासुदेवादि गुरुभ्यो नमः. प्रणम्य शिरसा देवं नारायणमशेषगम् रमा वक्षोजकस्तूरी पंकमुद्रित वक्षसम् श्रियः पतिमहं वन्दे श्रीवैकुण्ठनिकेतनम्. पंचरात्र प्रवक्तारम् आद्यं नारायणं गुरुम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतम् विघ्नं निघ्नन्ति सततम् విశ్వక్సేనం తమాశ్రయే. భక్తులందరూ ప్రాణాయామాన్ని ఆచరించండి. భక్తர்கள் எல்லாருமே ప్రాణాయామத்தை பண்ணுங்கோ. సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప ముద్రలే వకాందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పించండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం రానివారు అమ్మవారిని, స్వామివారిని ప్రార్థన చేయండి. பக்தர்கள் எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித फलपुरुषार्थ सिद्ध्यर्थम मनोवांछता फलसिद्ध्यर्थम राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये. सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा.
ब्रह्मपुनीमहे वैश्वदेवी प्रतिदेव्यागात् सर्वो विदपृष्ठाः तयावदन्तस्य धमाद्येषु वयज्ञस्यामपतयोर्हीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेन शिरोमयो भूः ज्यावा पृथिवीपै सापयोभिर्तावरि यज्ञे मा पुनीतां बृहद्भिः सवितस्तुभिः वरजिष्ठैर्देवपन्वभिः यज्ञे दक्षैः पुनाहिमायन देवा पुनता एनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृत गुण्डसं सर्वगं सपूतमस्नाति सुधितं मातरिस्वना पावमानेर्य अध्येति ऋषिभिः सम्भृत गुण्डसं तस्मै सरस्वती दुहे क्षीरकं तर्पिर्मधूदकं पावमाने स्वस्येनेहि सुदुगाहि पयस्वतीः ऋषिभिः सम्भृतोरसः ब्राह्मणे टुमृतकं हितं पावमानेर्दिशन्तनः इमल्लोकमथ अमं कामान् समर्थयन्तनः देवीर्देवैः समाभृताः पावमाने स्वस्येनेः सुदुगाहि घृतश्चतः ऋषिभिः सम्भृतोरसः ब्राह्मणे टुमृतकं हितं तेन देवा पवित्रेण आत्मानं प्रते सदा तेन सहस्रधारेण पावमान्यप्रणन्तु मा प्राजापत्यं पवित्रं ततोऽद्यामकं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्मपुनीमहेन्द्रस्य नीति सह मा पुनातु सोमस्वस्त्यावरुणः समीच्या आयमो राजा आप्रमृणाभिः पुनातु मा जातवेद मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओं शान्तिः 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 दोषोगाय बृहद्गाय मध्ये आधर्वणस्य हि देवं साभितारम् तमस्ति हि यो अन्तःसिन्धौ सूनुः सत्यस्य युवा नमद्रोघवाचं सुसेवम् सखा नो देवस्साविता सा आविषदमृता आनुभूरि उभे सुस्तुते सुगातावे इन्द्राय सोमामृत्विजः सुनोता च धावताम् स्तोतुर्योवच शृणबद्धवञ्चमे आयं विशन्तीन्द्राभोवयो न वृक्षमन्धासः विरप्सन् विवृथो ओजिहिरक्षस्विनीः सुनोता सोमपाप्ने सोममिन्द्राय वज्रिणे युवाजेते सा नः सपूरुष्टुतः पातन्ना इन्द्रापूषणादिदिप्पान्तु मरुताः अपान्नपाच्छिन्धवस्तप्तपादनपातो नो विष्णोरुतद्योः पादान्नो अद्या वा पृथिवी अभिष्टाये पातु ग्राभा पातु सोमो नो अम्हासः पातु नो देवी सुभगा सरस्वती पात्वग्निस्शिवा अस्य पायवाः पातान्नो देवाश्विना सुभस्पते उषासा नक्तोतना उरिष्यताम् अपान्नपादभिकृतेगयस्य चिद्देवत्वस्तर्वर्धया सर्वता आतये त्वष्टा मेदेव जुम्बज पर्जन्यो ब्रह्माणस्पतिः पुत्रैर्भ्रातृभिरते तन्नपा आतनो दक्षिणं त्रायामाणं सहाहा अंशो भगवरोडो मित्रो अर्यमादिदिप्पान्तो मरुताः अपतस्य द्वेषो अगमेदभिकृतो यावयच्छत्रुमन्ति तं धिये समस्विनः प्रावातन्न उरुष्याणा उरुज्वन्न प्रायच्छन् जो औष्पितर्यावयादच्छुनायाम् उदयेनमुत्तरण्ययाग्ने घृतेन आहुताम् समेनं वर्चाशास्त्रज प्रजया आजमहङ्क्रोधि इन्द्रेवं प्रातरं क्रोधस जातानामसद्वसे रायस्फोटेन संसृज जीवातावे जरसे एनयाम् यस्या कृण्मो हविर्गृहे तमग्ने वर्धया त्वम् तस्मै सोमो अधिब्रवदीं च ब्रह्माणस्पतिः यो अस्मान् ब्रह्मणस्पतेः अभिमन्याते सर्वं तण्डन्धयासि मे यामानाय सन्भते यो नः सोमसचं सुनो दिष्टं च आदिदे एषति पुत्रेणास्तमुखे पिष्टो अपायते यो नः सोमाभिदासा तिसनाभिर्यस्य निश्चाः अपतस्य बलन्तिरमहि वज्योर्वा धत्मना तेना सोमादेति पथा मित्रा भायन्ति द्रुहाः तेना नो वसागाहि एना सोमसा हन्त्यासूरान् रन्धया आसिनः तेना नो अधिवोचिताम् एना देवा असुराणामोजां सुवृणीध्वम्
तेन नः शर्मा यच्छताम् यथा वृक्षल्यपूजा समन्तम् पारिषस्वजेम् एवा परिष्वजस्तमां दधामां कामिन्यसो यथा मन्नापागा असाः यथा तु पर्णप्रपतन् पक्षो निहन्ति भूम्याम् एवा निहन्मिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः यथेमेद्या वा पृथिवी सद्यः पर्येत सूर्याः एवा पर्येमिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः वाञ्छामे तन्वाहं पादो वाञ्छाक्ष्यो वाञ्छा सख्यो अक्ष्यो वृषण्यञ्चाक्केशमान्ते कामे एन शुष्यन्तु मम त्वादोषनिस्तृशम् कृणोमि हृदयस्तृशम् यथा मम क्रतावसो मम चित्तमुपायासि यासाम् नाभिरारेहानम् हृदि संवरानम् कृतम् गावो घृतस्या मातरो मुं संवानयन्तु मे पृथिव्यै श्रोत्राय वनस्पतिभ्योऽग्नयेऽधिपतये स्वाहा प्राणाय अन्तरिक्षाय वयोभ्यो वायवेऽधिपतये स्वाहा दिवे चक्षुषे नक्षत्रेभ्यः सूर्यायाधिपतये स्वाहा समेमस्वत्थ आरूढस्तत्रापं सुवानं कृतम् तद्वै पुत्रस्य वेदानं तत्स्त्रीत्वा भारामसि पुंसि वेदेतो भवति तत्स्त्रियामनुशिच्यते तद्वै पुत्रस्य वेदानं तत्प्रजापातिरब्रवीत् प्रजापातिरणो मतिस्य नैवाल्याचीक्लुपत् त्रैषूयमन्यत्र दधत्पुमां समुदधदिह परिज्ञामे वसूर्यो हि एनां दिनीमागमम् रात्रि जगादिवाण्यद्धंसात्तेन आदेवारये विषम् मध्वा आवृञ्जेन हत्याः पर्वता गिरजो मधुपरुष्णीसिवा आलासमास्ने अस्तुजं हृदे नमो देववधेभ्यो नमो राजवधेभ्यः अधो ये विस्याणां वधास्तेभ्यो मृत्यो नमोऽस्तु ते नमस्ते अधिवाकाय परावाकाय ते नमः सुमत्ये मृत्यो ते नमो दुर्मत्यैता इदन्नमः नमस्ते यातधानेभ्यो नमस्ते भेषजेभ्यः नमस्ते मृत्यो मूलेभ्यो ब्राह्मणेभ्यः इदन्नमः अस्थिस्रं पारुस्रं हृदयामयम् बलासं सर्वं नाशयाङ्गे स्थायश्च पर्वासु निर्बलासं बलासिनाः क्षिणोमि मुष्टरं जाथां क्षिणद्यस्य बन्धानं मूलामुर्वार्वा एव निर्बालासेत प्रपाता सङ्गस्य सुको जाथाम् अधो इटा इव हायनो भद्राक्यवीरः उत्तमो अस्योटाधीनां तवा वृक्षा उपस्तजाः उपस्थिरस्तु सोऽस्माकं जो अस्माौ अभिदासाति सबन्धुश्च स बन्धुश्च यो अस्माौ अभिदासाति तेषां सबन्धुश्च स बन्धुश्च यो अस्माौ अभिदासाति तेषां च वृक्षाणामिवाहं भूयासमुत्तमः तलासा वृक्षाणामिवाहं भूयासमुत्तमः आबायो अनाबयो रसस्त उग्र आबयो आते एकरम्भमत्मसे विहक्तो नामाते पिता मदावाते नामाते मातां सहेन त्वमासयस्तमात्मा नमालयेत् बभ्रुश्च बभ्रुगर्णश्चापे हिनिरालाम् अलसाला आसिपूर्वा आशिलाञ्च आलाश्चुत्ताराम् नीलागलसाला यथेयं पृथिवी महीभूतानां गर्भमादधेम् एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी महीदाधारे मान् वनस्पतेन एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी महीदाधार पर्वतान् गिरीन् एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी महीदाधार विष्ठितं जगात् एवाते एध्रेतां गर्भो अनुसूतं सवेतवे ईर्ष्यायाध्राजं प्रथमां प्राथमस्य उतपादाम् अग्निं हृदय्यां स्वकन्दन्ते निर्वापयामसे यथा भूमिर्मृतमानामृतान् मृतमानस्तरां यथोतमृषोपना एवेर्षोर्मृतं मनाः अधो यत्ते हृदयस्ततं मानस्कं पाथयिष्णकम् ततस्त ईर्ष्यां चामिनिरोष्मानन्दृते एरिवां पुणन्तो मा देवजना पुणन्तु मनावोधिया पुणन्तु विश्वा भूतानि पवामानः पुनातु मां पवामानः पुनातु मा कृत्वे दक्षाय जीवसे अधो अरिष्टता आतये उभाभ्यां देवसवितः पवित्रेण सवेना च अस्मान् पुनेः जक्षाते
अग्नेरेवात्सदः एतु सुष्मणा उतेव मत्तो विलपन्नपायते अन्यमस्मदीक्षदृगन्तेदं व्रतस्तपर्वधाय नमो अस्तु तक्मने नमो रुद्राय नमो अस्तु तक्मने नमो राज्ञे वरुणाय त्विषीमते नमो दिवे नमः पृथिव्यै नमः ओषाधेभ्यः अयं जो आभिजोष विष्णुर्विश्वा रूपाणि हरेता कृणोति तस्मै एते ऋणाय बभ्रवे नमः कृणोमि वन्याय तक्मने इमायास्तिस्रपृथिवीस्तासां भूमिरुत्तमाम् तासामधित्वचो अहं भेषजं समूजग्रभम् श्रेष्ठामधिभेषजानां वसिष्ठं वीरोधानां सोमो भगाय वयामे एषु देवेषु वरुणो यथा रेवातिरणा दृढस्थिरासवस्थिता सथाम् उदस्थके सद्ब्रह्माणि रथो हकेशवर्धानीः कृष्णम् यानम् हनायस्तु पर्णा अपोवसा नादवमुत्पातन्ते त आवावृत्रम् तदा न ततस्यादिद्घृतेन पृथिवीम् यो ऊदुः पयस्वदे कृणधाप ओटाधे शिवा इदे जाथा मरुतो रुक्मवक्षसः ऊर्जम् च तत्रासमदञ्जापिन्वत यत्र नरो मरुतश्चिञ्च धामधु उदपृतो मरुतस्ताम् ईयत्त वृष्टिर्या विश्वा निवतस्पृणाति एजातिग्लः कन्ये एव तुन्नैरं तुन्धानापत्ये एव जायाम् ससृषेस्तपसो दिवानक्तम् च ससृषीः वरेण्यकृतरहमपो देवीरपह्वजेम् ओता आपकर्मण्या मुञ्चन्तु प्रणीतयेम् सज्जकृण्वन्त्वेतावे देवस्याच विदुस्तवे कर्मा कृण्वन्तु मानुषाः सन्नो भवन्तु ओषाधे शिवाः हिमवात प्रस्रावन्ति सिन्धौ समः सङ्गमः आपो हमश्चन्दद्देवीर्ददन् हृद्योतभेदजम् जन्मे अक्षोराज्योतपार्श्वप्रपादोश्चेत् आपस्तत्सर्वम् निष्कारन् भिषजाम् सुभेदत्तमाः सिन्धोपत्ने सिन्धूराग्ने सर्वाजा नद्याः स्तन दत्तनस्तस्याभेदजम् तेन आपो भुरजामहे पञ्चाशया पञ्चाशत्या संयन्ति मन्या अभितस्ताः सर्वा नश्यन्तु वाका आपतितामिव सप्ततयास्तप्ततिश्च संयन्ति ग्रैव्या अभिम् इतस्ताः सर्वा नश्यन्तु वाका आपतितामिव नवाचया नावतिश्च संयन्ति स्कन्ध्या अभिम् इतस्ताः सर्वा नश्यन्तु वाका आपतितामिव अवामापाप्मन्त्रजवसे सन्रोणयासिनः आमा भद्रश्च लोके पापन्धेत्यविकृतम् यो न पाप्मन्नजः आशितमुत्वाजहिमो वयम् पथामनो यावर्तानेन्यम् पाप्मानोपद्यताम् अन्यत्रास्मन्यच्छतसहस्राक्षो अवर्जः यन्वेदामदमृच्छत यमुद्विष्णुस्तमिज्जाहि देवा कपोता इषितो यदिच्छन्दूतो निरुत्य इदमा जगाम तस्मा अर्चाम कृणवा मनुष्योऽतं तन्नो अस्तु द्विपदे सञ्चतिष्पदे शिवकपोता इषितो नो अस्तनागाधे एव शकुनो गृहन्नाः अग्निर्ह विप्रो दशताम् हविर्नपरे हेति पक्षिणे नो वृणक्तु हेति पक्षिणे रदाभात्यस्मानास्त्रे पदम् गृणुते अग्निधाने शिवो गोभ्य उदपुरुषेभ्यो रोऽस्तु मानो देवा इह हिंसेत् कपोताः अर्चाकपोतन्न प्रणोदमिषं वदन्त परिगान्नायामः सल्लभयम् तोदिरितापदाने हित्वा न ऊर्जम् प्रपादात्पथिस्तः परिमेऽग्निमर्षत परिमे घामानेषत देवेत्वकृतस्रवक्क इमाम् आदाधर्षते जप्राधमप्रवतामा सदादा बहुभ्यपन्था मनुपस्पशानः योऽस्येते विपदो यश्च दुष्पदस्तस्मै यमाय नमो अस्तु मृत्यवे अमून् हेतिपाततृणीन्येतु यदलोको वदाति मोघ्रमेतत् यद्वा गपोतः पदमग्नौ कृणोति यो ते दूतो नीरुर्द इदमेतो प्राहितो प्रहीतो वा गृहन्नाः कपोतो लोकाभ्यामपादन्तदस्तु अवेरहत्या एदमापापत्यात् सवीरताय इदमासा सज्जात् पराङ्गेव परा आवत परा चेमनो संवदम् यथा आयमस्तत्वा गृहे रसम् प्रातिचाकाश नाभोगम् प्रतिचाकाशाने
देव इमं मधु नासञ्जातं जवं सरस्वत्याम् देव इमं मधु नासञ्जोतं जवं सरस्वत्या मध्ये मणावाचर्कृषुः इन्द्र आसेत् क्षीरापतिश्चक्रादक्षीणासा आसन् मरुतः सुदानावः यस्ते मदो वकेतो विकेतो जेनाभिहृत्यं पुरुषं कृणोति आरात्मदन्यावनानवृक्षत्वं शामि शतवल्साविरोह बृहत्फलाते तु भागे वर्षा वृद्धरुता आवरे माते वा पुत्रेभ्यो मृडकेशेभ्यश्च मे आयङ्गौ पृष्णीरक्रमे सादन्मातरं पुनः पितरं च प्रयन् स्वाहा अन्तश्चारति रोचनाश्च प्राणादापानतः यक्षन्महिष स्वाहा त्रिंशद्धामा विराजति वाक्पातङ्गो आशिश्रयत् प्रतिवस्तोरहर्जुभिः अन्तर्दावे जोहुतास्वे एतद्यादुधानक्षयानं कृतेन आराद्रक्षां सप्ततेन हत्वमग्नेन नो गृहाण उपादेतपासे पुत्रो वो ग्रीवा असारयत्पिता च पृष्ठेर्वोऽपि शृणातु यातु धानाः वीरद्वो विश्वतो वीर्यायमेन समाजीगमतु अभायं मित्रावरुणा विहास्तु नोर्चिषात्रिणो नदतं प्रतीचाः मा ज्ञातारं मा प्रातिष्ठां वेदन्त मिथो विज्ञान उपायन्तु मृत्युम् यस्येदमारजो युजस्तुजे जनावनं स्वाहा इन्द्रस्य रञ्जं बृहत् नाधृष आदादृशते दृढाणो दृढतस्वाह पुरा यथा व्यधिस्रव इन्द्रस्य नाधृषेतवाह स नो ददातु तां रयमुरुं पिशङ्गा सन्दृशम् इन्द्रपतिस्तुविष्टा भोजनेष्वाम् प्राज्ञये वाचा मेरयमृषभायक्षतीनां तनः परशतद्विषाः यो रक्षां सुरजोर्वत्यग्निस्तिग्मेन सोचिषा तनः परशतद्विषाः यः परस्याः परावतस्थिरो धन्वा आतिरोचाते तनः परशतद्विषाः यो विश्वाभिविपश्यात् भुवानासञ्च पश्यादे तनः परशतद्विषाः यो अस्य पारे रजासः शुक्रो अग्निरजा आयत तनः परशतद्विषाः वैश्वानरो न ऊतय आप्रयात् परावताः अन्यन्नसृष्टितेरुपाम् वैश्वानरो न आगामदिवं यज्ञं सजोरुपाम् अग्निरुक्थेष्वंहासु वैश्वानरोऽङ्गीरसां स्तोमा मुग्धं चाक्लपत् ऐषुध्यं नं स्वर्यमत् तथा वा आनं वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रं घर्ममीमहे चाक्लपृतो मृत्सोजते वसीं यज्ञस्तवया उत्तिरण् अग्निपरे धामा सुकामो भूतश्च भव्यस्य सम्राणे को विराजते उपप्रागात् सहस्राक्षो युक्त्वा सपथोरथम् सप्तारामन् विच्छन्ममवृका इवावे मदो गृहम् परेणो वृङ्क्ति सपदहरमग्निरेवादहन् सप्तारमत्रा नो जहि दिवो वृक्षमे वाचनेः यो नश्च पातशापतश्च पातो इष्टा नश्च पात् वृक्ष एव विद्युता आहत आमूलादनो सुष्युत् यो नश्च पातशापतश्च पातो इष्टा नश्च पात् सुनेपेस्त्रामिवा वक्षामम् तं मृत्यस्यामि मृत्यवे सिंहे व्याघ्र उतया प्रदाकौ तुतेरग्नो ब्राह्मणे दोर्येयाम् इन्द्रञ्जा देवी सुभगा आजजानः सा न एतु वर्चासा संवेदान् या हस्तिनि द्वीपिनि या हिरण्ये त्विषेरप्सुकोटया पुरुषेषु इन्द्रञ्जा देवी सुभगा आजजानः सा न एतु वर्चासा संविधान तथे अक्षेट्रोषभस्य वाचे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रञ्जा देवी सुभगा आजजानः सा न एतु वर्चासा संविधान राजन्ये दुन्दुभावायाताय मस्वस्य वाचे पुरुषस्य मायौ इन्द्रञ्जा देवी सुभगा आजजानः सा न एतु वर्चासा संविधान यशो हविर्वर्धतामिन्द्राजोतं सहस्रावेर्यं सुब्रूतं सहस्कृतं प्रसस्रा नमनो दीर्घाय चक्षासे अविष्पन्तं वर्धत संविधान सिंहे व्याघ्र उतया प्रदाकोत्पतिरग्नो ब्राह्मणे दोर्येयाम् इन्द्रञ्जा देवी सुभगा आजजानः सा न एतु वर्चासा संविधान
या हस्तिनि द्वीपिनि या हिरण्ये त्रिरप्सुगोषु या पुरुषेषु इन्द्रं या देवी सुभगा जजान सा न एतुवर्चा संविधाना दधे अक्षेत्रोषभस्य वाजे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रं या देवी सुभगा जजान सा न एतुवर्चा संविधानं राजन्ये दुन्दुभावायातायामस्तस्य वाजे पुरुषस्य माजो इन्द्रं या देवी सुभगा जजान सा न एतुवर्चा संविधानं यशो हविर्वर्धतामिन्द्राजूतम् सहस्रावीर्यं दुब्रोतं सहस्कृतं प्रसस्राणमनो दीर्घाय दक्षासे हविष्मन्तं मा वर्धयज्येष्ठता आदये अच्छा आन इन्द्रं यजतं ततोभिर्यशस्तिनं नमसा नाविधेम स नो राष्ट्रमिन्द्राजूतं तस्याते रातौ यशस्याम यशा इन्द्रो यशा अग्निर्यशा सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तामः ಶ್ರೀ ಪದ್ಮಾವತಿಯೈ ನಮಃ. ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಸಾನ್ನಿಧ್ಯದಲ್ಲಿ ನಡೆದು ಬರುತ್ತಿರುವ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ವೈಭವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಶನಿವಾರದ ಶುಭ ವೇಳೆ ಜಗನ್ಮಾತೆಯ ಮಂಗಳಕರವಾದ ಸಾನ್ನಿಧ್ಯದಲ್ಲಿ ಭಕ್ತಜನರು ಭಕ್ತಿ ಶ್ರದ್ಧೆಗಳಿಂದ ಕಲ್ಯಾಣೋತ್ಸವ ಸೇವಾ ವಿಧಿಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಿದ್ದಾರೆ. ಪಾಂಚರಾತ್ರ ಆಗಮ ಪ್ರಕಾರವಾಗಿ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಿರ್ವಹಿಸುತ್ತಾ ಇದೀಗ ಕನ್ಯಾದಾನದ ಸಂದರ್ಭ ಸನ್ನಿಹಿತವಾಗಿದೆ. ಪದ್ಮಾವತಿ ದೇವಿಯು ಪದ್ಮ ಸರೋವರದಲ್ಲಿ ಆವಿರ್ಭವಿಸಿದ್ದಾಳೆ. ಅದಕ್ಕೆ ಹಿಂದೆ ದೇವತೆಗಳು ಹಾಗೂ ರಾಕ್ಷಸರು ಮಥಿಸಿದ ಕ್ಷೀರಸಾಗರದಲ್ಲಿ ಆವಿರ್ಭವಿಸಿದ್ದಾಳೆ. ಕ್ಷೀರಸಾಗರ ಕನ್ಯಕಾ ಎಂದೇ ಆ ಜಗನ್ಮಾತೆಯನ್ನು ಹಾಡಿ ಹೊಗಳಿದ್ದಾರೆ. ಅಂತಹ ಜಗನ್ಮಾತೆಯನ್ನು ಕನ್ಯಾದಾನಪೂರ್ವಕವಾಗಿ ಭಗವಂತನಿಗೆ ಅರ್ಪಿಸುವಂತಹ ಮಹತ್ವಪೂರ್ಣವಾದ ಸಂದರ್ಭ ಇದಾಗಿದೆ. ಅದರ ಭಾಗವಾಗಿ ಕನ್ಯಾದಾನದ ವಿಧಿವಿಧಾನಗಳನ್ನು ವೀಕ್ಷಿಸುತ್ತಿದ್ದರೆ ಪರಮಾತ್ಮನ ಕರದಲ್ಲಿ ಪದ್ಮಾವತಿಯ ಕರವನ್ನು ಇಟ್ಟು ಈ ಮಂಗಳಕರವಾದಂತಹ ಕನ್ಯಾದಾನ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಪೂರ್ಣಗೊಳಿಸಿದ್ದಾರೆ. ಹಿಂದೆ ಕ್ಷೀರಸಾಗರದಲ್ಲಿ ಆವಿರ್ಭವಿಸಿದ ಸಂದರ್ಭದಲ್ಲಿ ಪುರುಷೋತ್ತಮನಾದಂತಹ ಪರಮಾತ್ಮನನ್ನು ಮಹಾಲಕ್ಷ್ಮಿಯು ಸ್ವಯಂ ವರಿಸಿದಳು ಎನ್ನುವಂತಹ ಮಾತಿದೆ. ಆಗಲೂ ಕೂಡ ಇಂತಹ ಕನ್ಯಾದಾನ ಪ್ರಸಂಗ ಎದುರಾಗಲಿಲ್ಲ. ಆದರೆ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪದ್ಮಾವತಿಯಾಗಿ ಆವಿರ್ಭವಿಸಿದ ಸಂದರ್ಭದಲ್ಲಿ ಆಗಲೂ ಕೂಡ ಪದ್ಮಾವತಿ ಹಾಗೂ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರನ ವಿವಾಹೋತ್ಸವ ಈ ರೀತಿಯಾಗಿ ನಡೆಯಲಿಲ್ಲ. ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪದ್ಮಾವತಿ ದೇವಿಯ ಹಾಗೂ ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣೋತ್ಸವದ ಸಂದರ್ಭದಲ್ಲಿ ಕನ್ಯಾದಾನ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನೆರವೇರಿಸಿದ್ದೇವೆ. ಮುಂದೆ ನಡೆಯುವ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನೆ ಹಾಗೂ ಮತ್ತಿತರ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ವೀಕ್ಷಿಸಿ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಹಾಗೂ ಮತ್ತಿತರ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ಕೂಡ ವೀಕ್ಷಿಸುವಂತಹ ಅವಕಾಶ ಭಕ್ತರಿಗೆ ಪ್ರಾಪ್ತವಾಗುತ್ತದೆ. ಇದೀಗ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನೆಯನ್ನು ಅರ್ಚಕರು ಪ್ರಾರಂಭಿಸುತ್ತಿದ್ದಾರೆ. ಅಭಿತಿಷ್ಠಾಮಿದೆ ಮಂಜುಂ ಪಾರ್ಷ್ಣ್ಯಾ ಪ್ರಪಾದೇನ ಚ ತಥಾ ವಸೋನವಾದೇಶೋ ಮಮ ಚಿತ್ತಮುಪಯಾಸಿ ಅಯಂ ದರ್ಭೋ ವಿಮನ್ಯಕಸ್ವಾಯಚಾರಾಣಾಯ ಚ ಮಂಡೋರ್ವಿಮನ್ಯಕಸ್ಯಾಯಂ ಮನ್ಯಸಮಾನೌಚ್ಯತೆ ಅಯಂ ಯೋ ಭೂರಿ ಮೂಲಸ್ತಮುದ್ರಮಾವತಿಷ್ಠಾದೆ ದರ್ಭಪೃಥಿವ್ಯಾ ಉತ್ಥಿತೋ ಮನ್ಯಸಮಾನೌಚ್ಯತೆ ವಿದೇಹ ನವ್ಯಾಂ ಚರಣಂ ವಿದೇ ಮುಖ್ಯಾನ್ನಯಾಮಸೆ वसोनवादेशो मम चित्तमुपायासि अस्ताद्योरस्तात् पृथिव्यस्ताद्विश्वामिदं जगात् अस्थिर्वृक्षा ऊर्ध्वस्तप्नास्तिष्ठाद्रोगो अयन्तव शतं जाभे एष जानीते सहस्रं सङ्गातानि च श्रेष्ठामाश्रावभेषजं वसिष्ठं रोगणाचानं रुद्रस्य मूत्रामस्मृतस्य नाभिः विषाणकानामवासि पितॄणां मूलादुत्थितावाते कृत नाशानि परोपे एहि मनस्पापकिमसस्तानि संसति परे एहि नत्वा आकामये वृक्षां वनानि सञ्चारगृहेषु गोषो मे मनाः अवसासा निस्सासा यत्पाराशासो पारिमजाग्रातो
यत्स्वपन्ताः अग्निर्विश्वान्यपातिष्कृतान्यदिष्टान्यारे अस्मद्दाधातु यदिन्द्रब्रह्मणा स्पातेऽपि मृषा चरामसि प्रजेतान आङ्गिरसो दुरितात्मात्तुम्हासः यो न जीवोचनमृतो देवानावृतगर्भोऽसि स्वप्नाम् वरुणानि ते मातायमपितरारुन्नामासि विद्मते स्वप्नचरित्रम् देवजामीनाम् पुत्रोऽसि यमस्य कराणः अन्ताकोऽसि मृत्युरासि तन्त्वा स्वप्नधा संविद्मसनस्वप्नदुष्टप्निया आत्मा हि यथा कलाम् तथा शफम् दधर्णम् सन्नयन्ति एवा दुष्टप्नियम् सर्वम् दुषते सन्नायामसि अग्निप्रातस्तवने पात्वस्मान् वै ईश्वानरो विष्णुरुद्विष्टुतम्भूः सरप्पावको द्रवेणे तथा त्वायुष्मन्तस्तः भक्षास्याम विश्वे देवा मरुत इन्द्रो अस्मानस्मिन् द्वितीये सवानेन जष्टुः आयुष्मन्त प्रियमेणाम् वदन्तो वयम् देवानाम् सोमातो स्याम इदम् तृतीयम् सवानम् कवेनामृतेन एजामसमैरायन्ताम् ते सौधन्वना स्वाराणसानास्विष्टिन्नो अभिवस्यो नयन्तु श्येनो जगायत्र छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा रुभुरास जगच्छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा वृषा आसितृष्टच्छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा न हि ते अग्ने तन्वः क्रूरमाणम् समर्च्याः कपिर्बाभस्थिते जानम् स्वम् जरायुगौरीव मेष एव वेशम् च विचोर्वत्ससे यदुत्तारद्रा उपारश्च खादातः श्रीकृष्णासुरोऽप्ससाप्सो अर्धयन्नम् सोन्बाभस्ति हरे तेभिरासभिः सुपर्णा वाचामक्रतोपतव्या खरे कृष्णा इशिरा आनर्तिषुः नियञ्च पारस्य निष्कृतिम् पुरूरेतो ओजधरे सूर्यश्चिताः अतम् दद्दुम् मङ्खमाखुमस्विन अन्नम् न हि ते अग्ने तन्वक्रूरमाणम् समर्च्याः कपिर्बाभस्थिते जानम् स्वम् जरायुगौरीव मेष एव वेशम् च विचोर्वत्ससे इदुत्तारद्रा उपारश्च खादातः श्रीकृष्णासुरोऽप्ससाप्सो अर्धयन् अंसोन्बाभस्ति हरे तेभिरासभेः सुपर्णा वाचामक्रतोपतव्या खरे कृष्णा इशिरा आनर्तिषुः नियञ्च पारश्च निष्कृतिम् पुरूरेतो ओजधरे दूर्यश्चिताः हतम् दर्दम् च मङ्खमाखुमस्वेन छिन्नम् शिरो अपे पृष्ठे श्रोणीतम् जरा यवान्नेन दातपे नक्षतम् मुखामधाभायङ्गणतम् धान्याय तर्दहे पतङ्गहेजभ्यः उपक्वसाम् ब्रह्मेवासम् स्थितम् हविर्नादन्त इमान्यवानहिम् सन्तो अपोदीताम् तर्दा आपते वघा आपते तृष्टा जम्भा आश्रोणोतमे य आरण्याव्यध्वरा एके तस्थव्यध्वरास्तान् सर्वान् जम्भयामसि वायोपोतपवित्रेण प्रत्यङ् सोमो अतिद्रुतः इन्द्रश्चैज्यस्तखा आपो अस्मान् मातरस्सोदयन्त् घृतेना नो घृतप्वः पुनन्तु विस्तम्भिरप्रवहन्ति देवी रुदजाभ्यस्तु चिरापूतजे एमि यत्किञ्चेदम् वारुणदेव्ये जनेभिद्रोहम् मानुष्या आश्चरन्ति अजिच्चाचेत्तव धर्मा इयोऽभिमानस्तस्मादेनासो देवरीरुषः उत्सूर्यो ध्वजेति पुरो रक्षांसि निजोर्वन्ने आदित्य पर्वादेभ्यो विश्वदृष्टो अदृष्टः निगावो गोष्ठे आसदन्यमृगासो अवीक्षत न्योन्मयो नदीनाम्या आदृष्टा अलिप्सत आयुर्ददम् विपश्चितम् श्रुताङ्गण्वस्य वीरुधम् आभारजम् विश्वभेदजेमस्यादृष्टान्निसामयत् ज्योश्चाम इदम् बृहन् दक्षिणया विपत्तु अनुस्वधाचेकिताम् सोमो अग्निर्वायुर्नः पादसविता भगश्च पुनः प्राणः पुनरात्मा न एतु पुनश्चक्षुः पुनरसुर्न एतु वैश्वानरो नो अदब्धस्तनोपा अन्तस्तिष्ठाति दुरितानि विश्वा संवर्चा पयासा तनोभिरगन्महिमना सा संतिवेन त्वष्टा नो अत्र वरे यकृणोत्तनो नो मारुष्टु तन्वो यद्विरिष्ट
ఈదాం తద్యుజవత్తారమింద్రం శుంభాం జ్యేష్ఠాయే అస్య క్షత్రం శ్రియం మహీం వృష్టిరేవ వర్ధయాతృణం అస్మై క్షత్రమగ్నేరోమావస్మై ధారేదం దయం ఇవం రాష్ట్రస్యాభివర్గే ఇవం రాష్ట్రస్యాభి క్రోణతం జజవత్తారం సబంధుశ్చాసా బంధుశ్చయో అస్మాం అభిదాసాతే సర్వం తండన్ధయా సమేజామానాయ సన్వతే ఏ పంథానో భావో దేవయానా అంతరాద్యావా పృథివీ సంచరంతే తేషామధ్యానం తమో వహాతి తస్మై మా దేవా పరే ధత్తేహ సర్వే గ్రీష్మో హేమంతస్థితేరో వసంతశ్చరద్వర్షాస్థితేనో దధాత ఆనో గోటభుజతా ప్రజాయాం నివాస ఇద్వత్సరణే స్యామ ఇదావత్సరాయ పరివత్సరాయ సంవత్సరాయ గుణత బృహన్నమాః తేషాం వయం సోమతో యజ్ఞయా నామపి భద్రే సౌమనసే స్యామ మానో దేవా అహిర్వధేత్సతోకాన్ సహ పూరుషాన్ సంజాతన్న విష్పారద్వ్యాత్తన్న సంజావన్నమో దేవ జనేభ్యాః నమోऽस्तु సదాయ నమస్తిరశ్చిరాజయే స్వజాయ బభ్రవే నమో నమో దేవ జనేభ్యాః సందేహన్మి దదా తతస్తమోతేహన్ వాహనో సందే జిహ్వయా జిహ్వాం తం భాస్నాః ఆస్యం ఇదమిద్వావో భేజమిదం రుద్రస్యాభేజం ఏనేషమేకా తేజనాం సదసల్యామపప్రపాత్ జాలాటే నాభిషంచత జాలాటేనోపాషంచత జాలాటముక్తం భేజం తేనానో మృణజీవతే సంజానోమయశ్చ నోమాచాన కించనామామత్ క్షమారపో విశ్వన్నో అస్తు భేజం సర్వన్నో అస్తు భేజం ఇదమేంద్రో మఘవాన్ కృణోత్ ఇదం జావ పృథివీ ఉభే ఇమే ఇదం మా దేవస్సావిత కృణోత్ ప్రియోదాతుర్దక్షిణాయ యహస్యాం యథేంద్రోద్యావ పృథివ్యోర్షస్వాన్యథాప ఓటాధేనుపతిష్వప్స్వాन्तః ते क्रोणत दरजमायोरस्मै यदमेन्द्रो मघवान् कृणोदं जावा पृथिवी उभे इमे यदं मा देवस्साविता क्रोणोत् प्रयोदातुर्दक्षिणाय यहस्यां यथेन्द्रोद्याव पृथिव्योरसस्वान्यथा पोटाधीषु यशस्वतेः एवा विश्वेषु देवेषु वजन्तर्वेषु एषतस्यामां यशा इन्द्रो यशा अग्निर्यशा सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्नामः यशा विश्वस्य भूतस्याहमस्मि यशस्नामः आनडभ्यस्तं प्राथमं धेनुभ्यस्तमारन्धते अधेन वेवजासे शर्मायच्छतिष्पदे शर्मायच्छत्वोटाधिः सह देवीरारुन्धते करत्पयस्वन्दं गोष्ठमायक्ष्मा उदपूरुषान् विश्वरूपं सुभगा मच्छावादामि जीवलां सानो रुद्रस्यास्तां हेतुं दोरण्णायतु गोभ्याः अयमाय आचर्यमा परस्तात्प्रतीतस्तुपः अस्या इच्छन्नग्रवेपते पदजायामजानाये अश्रामदीयमर्यमन्नन्यासां समानञ्जते अङ्गोऽन्वर्यमन्नस्या अन्यास्तमानमायाते धाता आधार पृथिवीन् धाताद्यावतसूर्यं धातास्य अग्रवेपतं तथा आतुप्रतकाम्यं मक्षमापो मधु मदेरायन्तां मक्षं सूरो अभरज्योतिषेकं मक्षं देवा उत विश्वेदपोचा मक्षं देवस्साविता अहं वेवेच पृथिवे तद्यामहमृतोन्दाजनयं साप्ता साकम् अहं सत्यमनोतं यद्वदामि अहं सत्यमनोतं यद्वदां यहं देवीं परिवाचं दिशश्च अहं जाजान पृथिवे तद्यामहमृतोन्दाजनयं सप्तसिन्धून् अहं सत्यमनोतं यद्वदामि यो अग्निटोमावदूषे सखायाः वैश्वानरो रत्नुभिर्नपुनातु वात प्राणेनेजिरो नमोभिः जावा पृथिवी पयासापयस्वते रतावारे यज्ञये एमा पुनीता बृहद्भिः सवितस्तु वैश्वानरो रत्नुभिर्मापुनातु वात प्राणेनेजिरो नमोभिः जावा पृथिवी पयासापयस्वते रतावारे यज्ञये न पुनीता वैश्वानरें सुरतामाराबद्धं दस्याजास्तन्वो विदरुष्ठाः गुणन्तसधमादेर्वयं स्यामपदायोर्हीणां
వైశ్వానరేం వర్చాస ఆరావద్దుం శుద్ధ భవంతు సుజాయప్పాభకాః ఇహేడాయాదమాదం వదంతో జోక్పశ్యేమ సూర్యముచ్చరంతం ఎత్తే దేవే నిరోతి ఎత్తే దేవే నిరోధి రామబంధ దామగ్రీవా ఓం శ్రేయోపసీయ ఆయత్ సంభూతం భూతం చిత్రకేతు ప్రభానాభాన్ సంభానే జ్యోతిష్మాగుస్తేజస్వానాద పగ్గుస్తపన్న భితపన్నే రోచనో రోచమాన శోభన శోభమాన కళ్యాణ చినావా భూవిలో అలమేలు మంగ తల్లి
बभूवामृता सर्वर्धामानः सुजन्मा अदब्धा सुर्भ्राजामानो हे एव त्रुतो धर्ता दाधारत्रीणि आयो धर्माणि प्रथमः ससादतो वपुं कृषे पुरूणि धाश्रयोनं प्रथम आविवेशायो वाच मनोदिताञ्चिकेताम् यस्ते शोकाय तन्वृन्दिरे चक्षरद्धिरण्यं शुचयो न स्वाहा अत्र आतथेते अमृता आरिणामास्मे वस्त्राणि विषयेरायन्ताम् प्रयदेते प्रातरं पूर्व्यङ्गस्तदस्तद आतिष्ठन्तो अजुर्यं कविसृजस्या मातरा आरिहाणे जाम्येधुर्यं पतिमेरा एथाम् तदोषुते महत्प्रोदुद्मन्नमः कविः काव्ये एनाकृणोमि यत्संयञ्च आवभियन्ता आवभिक्षामत्र आमहि रोधाजिक्रेवा वृधेते सप्तमर्यादा कवयस्तदक्षुस्तासाभिदेका मभ्यं हरोगात् आयोरः स्कम्भ उपामस्य नीडे पथां विसर्गे धरुणे एषु तस्थौ उतामृता सर्वता येमि कृण्वन्नसूरात्मा तन्वाहास्तत्सुमद्गुः उत वा शक्रोरत्तं दधाच्योर्जया आभ यत्स चातेह विर्दाः उत पुत्रः पितरं क्षत्रमेडे ज्येष्ठं मर्यादामक्वयन् स्वस्तये पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुराल वै हरिकी बेरसिति